श्री पितृस्तोत्रम् अर्चितानाम मूर्तानाम पितृणाम दीप्त तेजसाम नमस्यामि सदा तेषां ध्यानीनाम दिव्य चक्षुषाम इंद्रादीनाम च नेतारो दक्षमारे च योस्तथा सप्तर्षीणाम तथान्येषां तान्नमस्यामि कामदान मन्वादीनाम च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृतांजलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येहं कृतांजलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानाम मूर्तानाम पितृणाम दीप्त तेजसाम नमस्यामि सदा तेषां ध्यानीनाम दिव्य चक्षुषाम इंद्रादीनाम च नेतारो दक्षमारे च योस्तथा सप्तर्षीणाम तथान्येषां तान्नमस्यामि कामदान मन्वादीनाम च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृतांजलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दात्रिन् नमस्येहं कृतांजलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृतांजलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः
नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजं अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्या चन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवो व्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजं अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्या चन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवो व्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः
पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितृणां दीप्त तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्य चक्षुषां इन्द्रादीनां च नेतारो दक्षमारे च योस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावापृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्त तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्य चक्षुषां इन्द्रादीनां च नेतारो दक्षमारे च योस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावापृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः
तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्योदधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्योदधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव
तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां अमूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां अमूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रीन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः
जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते
सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः
ये तु तेजसी ये चैते सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितृणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारे च योस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारे च योस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं
यत एतदशे सतः ये तु तेजसिये चैते सोम सूर्याग्निमूर्तयः जगत् सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चैते सोम सूर्याग्निमूर्तयः जगत् सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः
अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसी ये चेते सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावापृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्यो दधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावापृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दात्रिन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान्
नमस्यामि पित्रनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोम सूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्ष्यमारेचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्दमसोस्तथा तान्नमस्यामहं सर्वान् पितृनप्योदधावपि नक्षत्राणां ग्रहाणां च वाप्यज्ञोर्नभसस्तथा द्यावा पृथिवोऽव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रिश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्याय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्य सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहं अग्निरूपांस्तथैवान्यान् नमस्यामि पितृनः अग्निशोममयं विश्वं यत एतदशे सतः ये तु तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्सर्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतामनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजा।